महाविष्णु शरणगति स्तोत्रम्। अकारार्तो विष्णुर्जगदुदयरक्षा प्रलयकृन् मकारार्तो जीवस्तदुपकरणं वैष्णवमिदम् उकारो नन्यर्हं नियमयति सम्बन्धमनयो स्त्री सारस्यात्मा प्रणव इममर्थं समदिशत् मंत्रब्रह्मणि मध्यमेन नमसा पुंस स्वरूपंगितं गर्भ्यं चिच्चितमीचितेन पुरतः पश्चादपि स्थानतः स्वातन्त्र्यं निजरक्षणं समुचिता वृत्तिश्च नान्योचिता तस्यैवेति हरोर्विच्य कथितं स्वस्यामि नार्हं ततः अकारार्तायैव स्वमहमतमह्यं न निवहाः नराणां नित्यानामयनमिति नारायणपदं यमास्मै कालं सकलं सर्वत्र सकला स्वस्था स्वाभिः स्युर्मम सहज कैङ्कर्यविदयः देहासक्तात् बुद्धिर्यदि भवति पदं साधु विद्यातृतीयं स्वातन्त्र्यान्धो यदि स्यात् प्रथममितर शेषद्वदीश्चेद्वितीयम् आत्मात्राणोन्मुखश्चेन्मतीति च पदं बान्धवाभासलोलः शब्दं नारायणाख्यं विषयचपलदीश्चेच्छुत्री प्रपन्नः नेतृत्वं नित्ययोगं समुचितगुणजातं तनुख्यापनञ्चोपायं कर्तव्यभागं त्वत मिथुनपरं प्राप्यमेवं प्रसिद्धं स्वामित्वं प्रार्थनां च प्रबलतरविरोधिप्रहाणं दशैतान् मन्तारं त्रायते चेत्यातिगतनियमः षट्पदोऽयं दिक्खण्डः ईशानां जगतामधीशदयितां नित्यानपायां श्रियं संश्रित्याश्रयणोचिता किल गुणस्याङ्घ्री हरेराश्रये इष्टोपायतया श्रिया च सहितायात्मैश्वर्यर्थये कर्तुं दास्यमशेषमप्रतिहतं नित्यं त्वं निर्ममः मत्प्रात्यर्थतया मयोक्तमखिलं सत्यच्च धर्मः पुनः मामेकं मदवाप्तये शमनमित्यार्तवसायं कुरु त्वामेकं व्यवसाययुक्तमखिल ज्ञानादिपूर्णो ह्यहं मत्प्राप्तिप्रतिबन्धकैर्विरहितं कुर्यां शुचं मा कृताः निश्चित्य त्वदधीनतां मयि सदा कर्माद्युपायान् हरे कर्तुं त्वक्युक्तमपि प्रपुत्तमनरं सीदामि दुःखाकुलः एतज्ज्ञानमुपेशो मम पुनः सर्वापराधक्षयं कर्तासीति दृढोऽस्मि ते तु चरणं वाक्यं स्मरन् सारतेः शाकानापुरिस्थितेन मनुना मूलेन लब्धात्मकः सत्ताहेतुककृज्जपेन सकलं कालं द्वयेन चिपन् वेदोत्थंसविहारसारथिदयागुम्फेन विस्मृतः सारज्ञो यदि कश्चिदस्ति भुवने नाथः स यूतस्य नः